श्रीकृष्णो जयति। सत्यं ज्ञानमनन्तं ब्रह्म शिवाजिस्तुतं भजद्रूपं गोविन्दं तम् अचिन्त्यम् इति वर्तते मूलपाठः। हेतुमदोषं नमस्यामः। तं गोविन्दम् अचिन्त्यं वर्तते, चिन्तयितुम् अस्माभिः चिन्तयितुं न शक्यते, अत एव सः अचिन्त्यः। अर्थात् पूर्णरूपेण चिन्तयितुं न शक्यते इत्यर्थः। केनापि रूपेण अत्यल्परूपेणापि तस्य चिन्तनं कर्तुं न शक्यते इति नार्थः। किन्तु वेदेषु यथा भगवान् वर्णितो वर्तते अथवा लक्ष्मीः वर्तते, तया दृष्टस्वरूपः भगवान् कथमस्ति, एवं रूपेण अस्माभिः चिन्तयितुं न शक्यते। कथं वर्तते भगवान्? सकलगुणपरिपूर्णः वर्तते। शङ्खचक्रादिकं धृतवान् इत्यादिकं वक्तुं शक्यते। अतः तेन रूपेण चिन्तयितुं शक्यते। परन्तु पूर्णरूपेण यत् भगवत्स्वरूपं वर्तते तत्स्वरूपं चिन्तयितुम्, आलोचयितुं, प्रतिपादयितुं, वक्तुं नास्माकं सामर्थ्यं नास्ति। वेदः एव वदति। वेदः किं वदति? वेदः सः अचिन्त्यः सः इत्येव वदति। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह अशब्दम् इति वर्तते। अशब्दम् इति उक्तं। शब्देन पूर्णरूपेण शब्देन प्रतिपादयितुं न शक्यते इत्यर्थः। साकल्येन अवक्तृत्वम् अशब्दत्वम्। साकल्येन कृत्स्नांशेन पूर्णरूपेण भगवतः गुणादिकं प्रतिपादयितुं न शक्यते इति दृष्ट्या अशब्दत्वम्। यतो वाचो निवर्तन्ते इति वर्तते। अस्माकं यन्मनः वर्तते तेन मनसा अस्माभिः पूर्णरूपेण भगवत्स्वरूपम् आलोचयितुमपि न शक्यते। अतः यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति उक्तम्। किञ्चित् रूपेण मनसः विषयो भवति सः। मनसि तस्य स्मरणं कर्तुं शक्यते। अत एव उक्तं गोविन्दं तमचिन्त्यं हेतुम् अदोषं नमस्यामः इति। एवञ्च शिवादिस्तुतम् इति कथनेन तत्र मोक्षेऽपि शिवादयः संस्तुवन्ति, स्तोत्रं करिष्यन्ति, स्तुवन्ति इति। मोक्षस्वरूपं कथं भवति इत्यपि उक्तम्। अनन्तरम् अदोषम् इत्युक्तं। दोषदूरत्वम् इति वर्तते द्वितीयाध्यायस्य विषयः। अनन्तरं भजद्रूपम् इत्यनेन तृतीयाध्यायस्य स्वरूपम् उक्तम्। अस्माकं भजनीयो वर्तते भगवान् विष्णुः इति उक्तम्। अत एव सः भजद्रूपम् इति उक्तम्। सः भजनीयः, भजनीय सुन्दररूपं वर्तते भगवतः। भजनीयः अर्थात् भक्त्यादिद्वारा भगवतः स्वरूपं प्रति गन्तुं शक्यते इत्यर्थः। अतः तृतीयाध्यायस्य विषयः अत्र प्रतिपादितः। प्रथमाध्यायस्य विचारः सकलगुणपरिपूर्णत्वं। तत्पुनः सत्यं ज्ञानमनन्तं ब्रह्म इत्यादिना उक्तम्। अदोषम् इत्यनेन दोषदूरत्वं द्वितीयाध्यायस्य विषयः तदुक्तम्। भजद्रूपम् इति भक्त्यादिभिः, भक्तिज्ञानवैराग्यादिभिः भगवान् उपास्यः इति मोक्षोपायत्वं तृतीयाध्यायस्य
अर्थः अत्र उपवर्णितः। अनन्तरं गोविन्दम् इति वर्तते, स एव मुक्तिदाता इत्यर्थः गोविन्दशब्दस्य। मुक्तिं प्रयच्छति इत्यर्थः वर्तते। शिवादिस्तुतम् इति वर्तते। अतः एतेषु शब्देषु चतुर्थाध्यायस्य स्वरूपं प्रतिपादितं, फलाध्यायस्य स्वरूपं प्रतिपादितम्। एवञ्च मङ्गलाचरणे एतत् सर्वम् उक्तम्। अनन्तरं सूत्रांशुभिः तमांसि विदस्य वस्तूनि यः परीक्षयते स जयति सात्यवते यो हरिः अनुवृत्तः न तप्रेष्ठः इति वर्तते। अनन्तरं वेदव्यासस्य अभिवन्दनं क्रियते। कुतः? साक्षात् वेदव्यासः एव उपनिषत्प्रस्थानस्य कर्ता, वेदानां विभागं कृतवान्। अस्माकं कलियुगे यत् मन्त्राः आवश्यकाः वर्तन्ते तेषां मन्त्राणां सङ्कलनं वेदव्यासेनैव कृतो वर्तते। अतः उपनिषत्प्रस्थानस्य प्रदाता उत्सन्नं वेदं चतुर्धा व्यभजत् चतुर्विंशतिदा पुनः शतदा चैकदा चैव तथैव च सहस्रदा कृष्णो द्वादशदा चैव पुनस्तस्यार्थवित्ते चकार ब्रह्मसूत्राणि येषां सूत्रत्वमञ्जसा अल्पाक्षरमसन्दिग्धं सारवद्विश्वतोमुखम् अस्तोभमनवद्यं च सर्वोत्तम सूत्रविदो विदुः इति स्कान्दे उच्यते। अतः वेदविभागं विधाय उपनिषदादिकं दत्तवान्, अर्थात् उपनिषत् प्रस्थानस्य प्रदाता भवति भगवान् श्रीवेदव्यासः। अनन्तरं किं कृतवान् सः? वेदार्थनिर्णयार्थं ब्रह्मसूत्राणि चकार, तदेव उच्यते। अनन्तरं पुनः स्त्रीशूद्रब्रह्मबन्धूनां त्रयीन श्रुतिगोचरा इति भारतमाख्यानं कृपया मुनिना कृतम् इति। सर्वेषां वर्णानां कृते मोक्षः भवेत्, भक्तानां कृते मोक्षः भवेत् इति दृष्ट्या भागवतादि पुराणानि रचयामास, महाभारतं च रचयामास। अतः महाभारते वेदादप्युत्तमम् अर्थम् इति वर्तते। वेदेषु योऽयमर्थः प्रतिपादितः तस्मादपि विशेषार्थाः महाभारते सन्ति। अतः महाभारतस्य योऽयम् अल्पभागः उपलभ्यते इदानीमस्माकं भगवद्गीता इति, तत्र पुनः सर्वे विषयाः तत्र उपलभ्यन्ते। तस्य अध्ययनेन सर्वेषां वर्णानां मोक्षः भवति इति वेदव्यासेन गीताप्रस्थानमपि रचितम्। एवञ्च उपनिषत्प्रस्थानं, सूत्रप्रस्थानं, भगवद्गीताप्रस्थानम् इति प्रस्थानत्रयमपि भगवता वेदव्यासेन प्रदत्तम्। तस्य अनुग्रहविशेषः। अतः एव यदि यः कोऽपि आचार्यपुरुषः प्रस्थानत्रयस्य यदि व्याख्यां करोति तदानीं सोऽपि आचार्यः दार्शनिकाचार्यः भवति। परन्तु सर्वेषां दर्शनाचार्याणां रामानुजाचार्यः, शंकराचार्यः, मध्वाचार्यः, निम्बार्काचार्यः, वल्लभाचार्यः, बलदेवोपाध्याय आचार्यः इत्यादयः ये आचार्याः सन्ति तेषाम् आचार्य पदवी कथं प्राप्ता, कथम् उपलब्धा इति चेत् एतेषां प्रस्थानत्रयाणां व्याख्यानेन। एवञ्च प्रस्थानत्रयस्य कर्ता कः? भगवान् वेदव्यासः स्वयं नारायणः एव भगवत्वेन अवततार। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः इति वर्तते। अतः वेदव्यासो नाम न कश्चित् ऋषिः,
साक्षात् भगवान् नारायणः एव। शङ्करभाष्येऽपि आरम्भे एतदुच्यते शङ्करं शङ्कराचार्यं केशवं बादरायणम् इत्येव उच्यते। अतः वेदव्यासः साक्षात् नारायणः वर्तते। तेन किं कृतम् इति अत्र उच्यते। अतः तेनैव सर्वेषाम् आचार्याणाम् आचार्यपदत्वं तेनैव प्रदत्तं वर्तते। इदानीं तदुच्यते, तत् स्मृत्वा गोविन्दभाष्ये उच्यते सूत्रांशुभिः तमांसि व्युदस्य वस्तु सुतः सत्यवते सात्यवतेयः इत्यस्य अर्थः कः? सत्यवतेः सत्यवती वर्तते, सत्यवत्याः सूनुः पुत्रः, अतः सात्यवतेयः भवति वेदव्यासः कृष्णद्वैपायनः। सः एव महान् सूर्यः। अत्र गोविन्दभाष्ये उच्यते वेदव्यासः एव महान् सूर्यः। सूर्यः किं करोति? प्रातःकाले स्वकिरणेभ्यः सः तमांसि नाशयति। एवमेव वेदव्यासाख्यसूर्यः ब्रह्मसूत्राणि चकार। सूत्राणि एव वेदव्यासाख्यसूर्यस्य किरणाः इति वर्तन्ते, रश्मयः। एवञ्च सूत्राणि विरच्य तेभ्यः सूत्रेभ्यः एव अंधकारं किरणेभ्यः यथा अंधकारं नाशयति सूर्यः, तद्वदेव अयं वेदव्यासः सूत्रकिरणेभ्यः, सूत्रसमूहः वर्तते, तेभ्यः अज्ञानरूपस्य अंधकारस्य नाशनं कृतवान्। कृत्वा यदा तमः नष्टं भवति, तमसः नष्टत्वं पुनः प्रकाशं दत्वा यद्वस्तु यत्र वर्तते इति तद्वस्तुनः प्रकाशनं करोति भगवान्। आलोकः सूर्यः किं करोति? अस्माकं एतद्वस्तु अत्र वर्तते इति कथं ज्ञायते? यदा सः प्रकाशं ददाति तदानीमेव तस्य वस्तुनः प्रकाशो भवति। एवमेव अयं वेदव्यासाख्यसूर्यः वस्तुतत्त्वं सः प्रकाशितवान्। जगति वस्तुतत्त्वं सः प्रकाशितवान् इति वर्तते। यद्यद्वस्तु कुत्र कुत्र वर्तते इति तत्सर्वं प्रकाशितवान् सूर्यः। वेदव्यासाख्यसूर्यः ब्रह्मसूत्राणि विरच्य वस्तुतत्त्वं प्रकाशयति इत्यस्य अर्थः कः इति चेत् धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदम् इति वर्तते। वेद्यं वास्तवं वस्तु अत्र शिवदम् इति वर्तते। मंगलदं मोक्षदं वस्तु किं? भगवानेव। अतः वस्तुतत्त्वम् इत्यस्य भगवत्स्वरूपम् इत्यर्थः। सः भगवत्स्वरूपं प्रकाशितवान् कः? वेदव्यासः। तदेव उच्यते। अतः सूत्रांशुभिः तमांसि विदस्य अर्थात् अज्ञानस्य विनाशं विधाय अन्यान् मतानि निरस्य वस्तूनि यः परीक्षीयते इति वर्तते। वस्तुतत्त्वं प्रकाशयते, परन्तु तत्पूर्वम् अन्यद् यद् अवस्तु आसीत् तत्सर्वस्यापि निराकरणं कृतं। सा जयति सात्यवतेयः हरिः अनिवृत्तः नतप्रेष्टः इति वर्तते। नतप्रेष्टः इत्यस्य भक्तप्रियः इत्यर्थः। यः नमस्कारं करोति सः नतः इति उच्यते। तस्य प्रेष्टः नाम प्रियः, अर्थात् भक्तप्रियः। कः?
भगवान् विष्णुरेव। अथ नतप्रेष्टः भक्तप्रियः कः? सात्यवतेयः हरिः। हरति अस्माकं सर्वमपि पापम्, अतः सः हरिः, सः जयति इति गोविन्दभाष्ये भक्तप्रिय हरिः अनुवृत्तः इति वर्तते। अनुवृत्तः इत्यस्य सर्वत्र व्यापकः, सर्वेषु वस्तुषु सः वर्तते, सर्वव्यापकः, सर्वस्तुत्यः वर्तते सः भगवान्। कः? हरिः। स अयमेव वेदव्यासः। एवञ्च वेदव्यासाख्य सूर्यं प्रति इदानीं भाष्यकारः प्रणामं कुरुते, प्रणामं करोति। कथं? सः जयति लोके, स एव उत्कृष्टो वर्तते, सकलगुणपरिपूर्णः, सर्वदोषविदूरः, सकल नारायणं सुरगुरुं जगदेकनाथं भक्तप्रियं सकललोकनमस्कृतं च त्रैगुण्यवर्जितम् अजं विभुम् आद्यम् ईशं वन्दे भवग्नम् अमरासुरसिद्धवन्द्यं सर्वैरपि अयमेव वन्द्यो वर्तते इति महाभारतस्य मङ्गलश्लोके यदुच्यते तदेव अत्रापि उक्तम्। अनन्तरं भाष्ये एवं वदति आचार्यः, द्वापरे वेदेषु समुत्सन्नेषु संकीर्णप्रज्ञैः ब्रह्मादिभिः अभ्यर्थितः भगवान् पुरुषोत्तमः श्रीकृष्णद्वैपायनः सन् तान् उद्धृत्य विभवाज। तदत्तनिर्णेत्रीन् चतुर्लक्षणीं ब्रह्ममीमांसाम् आविश्चकार इत्यस्ति कथा स्कान्दी इति गोविन्दभाष्ये उच्यते। किमुच्यते अत्र? द्वापरे सर्वत्र स्कान्दे किं वर्तते, स्कान्दे इयं कथा वर्तते इति गोविन्दभाष्ये उक्तम्। स्कान्दे किं वर्तते? द्वापरे सर्वत्र ज्ञानाकुलीभूते ब्रह्मरुद्रादिभिः अर्चितः भगवान् नारायणः व्यासत्वेन अवततार इति गौतमस्य ऋषेः शापात् ज्ञाने त्वज्ञानतां गते संकीर्णबुद्धयो देव शरण्यं शरणं ययुः इति स्कान्दे वर्तते। तद् अत्र उल्लिखितो वर्तते। स्कान्दे एतत् सर्वम् अस्ति। अर्थात् द्वापरयुगे कदाचित् गौतमस्य योऽयम् आश्रमः आसीत्, अनावृष्टिकाले सर्वे ऋषयः तत्र आसन्। कुत्र? गौतमस्य ऋषेः आश्रमे निवसन्ति स्म। अनन्तरम् अनावृष्टिः अपगता। सर्वे स्वं स्वं देशं गन्तुम् उत्सुकाः सन्तः भगवन्तं गौतमं प्रत्यागत्य गन्तुम् अनुज्ञां प्रददातु इति प्रार्थितवन्तः। तदानीं गौतमः अद्य मास्तु श्वः गच्छन्तु इति उक्तवान्। पुनः परदिने पुनरागत्य यदा प्रार्थयामासुः तदानीं पुनः गौतमः अद्य मास्तु श्वः गच्छतु इत्यम् एवं क्रमेण एव उत्तरं ददाति स्म। तदानीं ऋषयः मायागां निर्मीय यत्र गौतमः सञ्चरति तत्र इमां गां मायारूपां गां स्थापितवन्तः। यदा गौतमः ऋषिः किञ्चिदिव जलस्य तदुपरि प्रेक्षणमकरोत् तदानीमेव सा गौः मृतिङ्गता। तदानीं झटिति प्रत्यक्षताङ्गताः ऋषयः सर्वे सम्मील्य
यत्र गोहत्या संपन्ना तत्र न वयम् अध्ययनाध्यापनादिकं न कुर्मः इत्युक्त्वा तस्माद् आश्रमप्रदेशात् स्वं स्वम् आश्रमप्रदेशं जग्मुः। तदानीम् अयं ऋषिः सर्वं विज्ञाय ज्ञानस्य लोपः भवतु इति शापम् अदात्, शापं ददौ। तेन शापेन द्वापरे सर्वत्र ज्ञानलोपः संपन्नः। अर्थात् ज्ञाने त्वज्ञानताङ्गते तदेव उच्यते। अपपाठादिना वेदः तिरोहितः सञ्जातः। तदानीं यज्ञयागादिकं कर्तुम् अशक्ताः ब्राह्मणाः, देवतानां यागीयः आहारः नैव उपलब्धः, अतः देवैः सर्वैः सम्भूय ब्रह्माणं स्वीकृत्य भगवन्तं हरिम् एत्य तत्र प्रार्थयामासुः अवताराय ज्ञानस्य पुनः प्रसाराय। तदानीं भगवान् हरिः वेदव्यासरूपेण अवततार। वेदान् विभज्य ब्रह्मसूत्राणि विरचय्य महाभारतम् आरचय्य सर्वमपि ज्ञानं प्रदत्तवान्। प्रज्वालितो ज्ञानमय प्रदीपः केन? वेदव्यासेन। तदेव अत्र उच्यते। द्वापरे वेदेषु समुत्सुन्नेषु इति वर्तते भाष्ये। वेदाः सर्वे समुत्सन्नाः ऋषिशापेन संकीर्णप्रज्ञैः ब्रह्मादिभिः अभ्यर्थितः भगवान् पुरुषोत्तमः। तदानीं ब्रह्मादयः सर्वे भगवन्तं हरिं प्रति गत्वा प्रार्थयामासुः। तदानीं स एव पुरुषोत्तमः नारायणः कृष्णद्वैपायः सन् तान् उद्धृत्य विभवज इति वर्तते। अर्थात् वेदान् पुरस्कृत्य वेदान् पुनः स्वीकृत्य चतुर्धा व्यभजत्तांश्च चतुर्विंशतिदा पुनः इति वर्तते। ऋग्वेद यजुर्वेद सामवेद अथर्व इति वेदेन चतुर्धा विभभाज भङ्क्ते धातुः, अतः विभागं कृतवान् इत्यर्थः। विभज्य पुनः ऋग्वेदे चतुर्धा व्यभजत्तांश्च चतुर्विंशतिदा पुनः इति वर्तते। चतुर्विंशति ऋग्वेदशाखाः विनिर्मिताः, एकोत्तरशतं शाखाः यजुर्वेदे निर्मिताः, सहस्रशाखाः सामवेदे निर्मिताः, 12 शाखाः अथर्ववेदे, 12 श्लोकाः समुत्पन्नाः। इदानीं ताः शाखाः नैव समुपलभ्यन्ते। सामवेदे सहस्रशाखाः, तत्र केवलं तिस्रः शाखाः उपलभ्यन्ते, अथवा चतुस्रः शाखाः उपलभ्यन्ते, अन्यत् सर्वं विनष्टम्। ऋग्वेदेपि इयमेव स्थितिर्वर्तते तदुक्तम्। अनन्तरं वेदविभागानन्तरं तदर्थनिर्णेत्रीं तस्य अर्थस्य वेदार्थस्य निर्णयार्थं चतुर्लक्षणीं ब्रह्ममीमांसाम् आविष्चकार। अर्थात् ब्रह्मसूत्राणि रचयामास। चतुर्लक्षणी वर्तते इयं ब्रह्ममीमांसा। चतुर्लक्षणी इत्यस्य अर्थः कः? अत्र लक्षणशब्दः अध्यायवाची। चतुरध्यायात्मिका ब्रह्ममीमांसा तेन व्यरचि इत्यर्थः। इति स्कान्दे उक्तं। वेदेषु खलु कर्मणः निखिलपुमर्थहेतुत्वं विष्णोस्तु कर्माङ्गत्वं स्वर्गादेः कर्मफलस्य नित्यत्वं जीवस्य प्रगतिश्च स्वतःकर्तृत्वं
परिच्छिन्नस्य प्रतिबिंबस्य भ्रान्तस्य या ब्रह्मणा एव जीवत्वं भ्रान्तस्य वा ब्रह्मणा एव जीवत्वं चिन्मात्र ब्रह्मात्मकत्व धीमात्रादि धीमात्रादेव अस्य जीवस्य संसृति विनिवृत्तिः इत्यापाततः अर्थाः दुर्मतिभिः प्रतीयन्ते। गोविंद भाष्ये उच्यते किमुच्यते दुर्मतयः एवं कृतवन्तः दुर्बुद्धयः एवं लोके प्रसारं कृतवन्तः। किमिति प्रसारं कृतवन्तः वेदेषु केवलं कर्मणः निखिलपुमर्थहेतुत्वं वेदेषु भगवद्विचारो नास्ति केवलं कर्मणः विचाराः सन्ति। कर्म यदि कर्म करोति यागादि कर्म करोति तर्हि एव मोक्षः उपलभ्यते। अतः स्वर्गं वा भवतु मोक्षो वा भवतु सर्वस्यापि पुमर्थस्य कारणं किं कर्म इति कर्मवादिनः मीमांसकाः एवम् अब्रुवन् इति उक्तम्। अनन्तरं नैव वेदे विष्णुः कथितः किल इति चेत् कर्माङ्गत्वं विष्णोः ज्योतिष्टोमयागः क्रियते देवः कः विष्णुः एवञ्च कर्माङ्गतया विष्णोः स्वीकरणं न सर्वोत्तमत्वरूपेण मोक्षदातृत्वेन रूपेण इति दुर्मतिभिः एवं व्यवस्था कृता। अनन्तरं स्वर्गादेः कर्मफलस्य नित्यत्वं कर्मफलं किं स्वर्गः तस्य नित्यत्वं वर्तते इति मीमांसकाः अकथयन्। अनन्तरं जीवस्य प्रकृतेश्च स्वतःकर्तृत्वं स्वातन्त्र्यरूपेण प्रकृतेः एव कर्तृत्वम् इति सांख्याः वदन्ति। जीवस्यैव कर्तृत्वम् इति वदन्ति नास्तिकाः। अन्यः परमात्मा नास्ति स्वतन्त्रकर्ता नास्ति अयमेव जीवः स्वतन्त्रकर्ता इति नास्तिकाः अब्रुवन्। परिच्छिन्नस्य प्रतिबिंबस्य भ्रान्तस्य वा ब्रह्मण एव जीवत्वं प्रतिबिंबीभूतः मायया समुत्पन्नः अंतःकरणावच्छिन्नः अथवा मायावच्छिन्नः अथवा अंतःकरणावच्छिन्नः अथवा अंतःकरणे प्रतिबिंबितः अयं जीवः वर्तते अयं परिच्छिन्नः वर्तते अतः एव अयं भ्रान्त्या कल्पितः वर्तते अविद्यया कल्पितो वर्तते अयं जीवः इति अयमेव जीवः साक्षात् ब्रह्म इति अद्वैत वेदान्ते प्रतिपादितम् इति उच्यते। ब्रह्मण एव जीवत्वम् अतः अहं ब्रह्मास्मि इति उक्तम्। अतः जीवः एव ब्रह्म जीवादतिरिक्तं ब्रह्म इति नास्ति इति ब्रह्मण एव जीवत्वम्। अनन्तरं चिन्मात्र ब्रह्मात्मकत्वं चैतन्यस्य ब्रह्मणश्च ऐक्यं वर्तते इति प्रतिपादितवन्तः। तैः मायावादिभिः किमुच्यते इति अत्र उच्यते। केचन पुनः अविद्या प्रतिबिंबितः अविद्यावच्छिन्नः अयं जीवः एवं च अयं विशिष्टः वर्तते निर्गुण ब्रह्म वर्तते तत्तु शुद्धं वर्तते शुद्धस्य विशिष्टस्य च ऐक्यं न भवति इति केचन वदन्ति। अतः किमुक्तं जीवो नाम चिन्मात्रं
अल्पादिगुणरहितः अल्पत्वादिगुणरहितः जीवः चिन्मात्रं जीवः तस्य च चैतन्यात्मकस्य ब्रह्मणश्च अभेदः निर्गुणब्रह्मणस्य च अभेदः इति अद्वैते केचन एवमपि वदन्ति इति निर्गुणब्रह्मात्मैक्यवादिनः इति तदपि उच्यते। अतः आत्मकत्वं चिन्मात्र ब्रह्मात्मकत्व धीमात्रादेव अस्य जीवस्य एवञ्च जीवस्य संसारात् निवृत्तिः कदा भवति इति चेत् यदा अहं ब्रह्मास्मि इति वाक्येन जीवस्य ब्रह्मतादात्म्यज्ञानं समुत्पद्यते तदानीमेव संसारात् अयं जीवः निवृत्तो भवति मुक्तो भवति इत्यपि उक्तम् इति एतैः उच्यते। इति आपाततः अर्थाः दुर्मतिभिः प्रतीयन्ते प्रतिपादिताः सन्ति प्रतीयन्ते अतः आपाततः एवम् अर्थं वदन्ति। तानिमान् पूर्वपक्षान् विधाय भाष्यकारः अत्र किं करोति तानिमान् पूर्वपक्षान् विधाय पूर्वपक्षान् विधूय इत्यर्थः सर्वानपि पूर्वपक्षान् निरस्य परस्य विष्णोः स्वातन्त्र सर्वकर्तृत्व सार्वज्ञ पुमर्तत्वादि धर्मक विज्ञानस्वरूपत्वं निरूप्यते। अतः अयं भाष्यकारः किं करोति तान् सर्वान् अपि पूर्वपक्षान् निरस्य अथवा तान् सर्वान् अपि विचारान् पूर्वपक्षस्थाने निक्षिप्य सिद्धान्तरूपेण सः विष्णोरेव स्वतन्त्रत्वं सर्वकर्तृत्वं सार्वज्ञम् अनन्तरं पुमर्तहेतुत्वं विज्ञानस्वरूपत्वम् एतत् सर्वम् अत्र भाष्ये इदानीं निरूप्यते। तथा हि इति तस्य निरूपणप्रकारः इदानीं प्रदर्श्यते। हरे नमः।